युगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे श्री भू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् अस्य यजमानस्य अंदरू मी गोत्राన్ని మనసులో స్మరించండి మీ పేరుని మీ ధర్మపత్ని పేరుని మీ పిల్లల పేర్లని మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి అందరూ చెప్పండి మమ సహకుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ऐश्वर्य अभिवृद्ध्यर्थम सत्संतान सौभाग्य सिद्ध्यर्थम राजद्वारे राजमुखे सर्व अनुकूल सिद्ध्यर्थम श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवं श्री वैखानस भगवच्छास्त्र मार्गेण आचार्य मुखेन अहम कारयिष्ये सर्वं श्री श्रीनिवास अर्पणमस्तु। ओम नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रतसभां मे गोपाय एतदभ्याः सभासदः तानिन्द्रियावतः कुर सर्वमायुरुपासदां सर्वेभ्यः श्री वैष्णवेभ्यो नमः सर्वेभ्यः श्री महाभागवतेभ्यो नमः। इदं ब्रह्म पुणीमहि ब्रह्मा पुनातु श्रीवेंकटेशमति सुंदर मोहनांगं श्रीभूमिकान्तमरविन्दतलायताक्षं प्राणप्रिया परमपङ्कज कम्भुकण्ठं ब्रह्मेश वन्द्यमरदम् अमृतं भजामि। भृग्वत्रिकस्य ममरीच मध्ये स्थित्वासने कुसुमये समुदीरयन्तं श्रीशास्त्रधारमखिलं विखनो मुनीन्द्रं भूयो नमामि भुवनैकगुरुं प्रसन्नं श्रीमते विकनसे नमः। भृगुमरीच अत्रिकस्य मेभ्यो नमः। शुक्लाम्बरधरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्वरितवक्त्राद्या पारिषत्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तवाश्रये। स्रोतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविने विघ्नसे नमः। सूत्राणामन्यक्लुप्तानां नेत्रं यज्ञस्तडीकृतं सूत्रं वैखानसं वन्दे भगवत्कर्मसूचकम्। ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्मा भगवत्कर्म करिष्यात् भगवान् न मन्यतां प्राणनायम्या।
अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्योह विभव अंतर्यामि अर्चावतार स्वरूपस्य श्री भूनीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि परिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याहवाचनाक्यंकर्मकरिष्यन्नादो निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेन आराधनाक्यंजकर्मणि तरङ्गकरकाराधनं करिष्ये। ओं धाराजलप्तशिरमान शेषधरच्चरित्र परिपूरितेषु अपोभिगृह्णन् प्रतिमादकिष्ये कृणामि दत्तागं सुधर्गं सुधर्मा इदमावश्यमा शपथमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये ते शतं वरुणये सहस्रं यज्ञया पाशापदरा पुरुत्रा तेभ्यो न इन्द्रस्य विदोतविष्णुर्विष्णे देवा अमञ्जन्नमर्तस्वस्या अस्मिन् कुम्भे वरुणमावाहयामि समावाहयामि रक्ताम्बरमावाहयामि यादस्पदमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुण प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनं चतुर्बाहुं संगतिकृतसमन्वितं जयापदं संगकेतं सुपुष्पर्थवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् आग्नेयुयस्मात् जामहे त्वा विश्वे तथा त्वं हितो न शम्भो राजन्ते दोदन्नधत्तां प्रैष्यामरीशो विपधानामनादर्यामि सस्तान्नपितान् तथातु पद्माकारमण्डले वोम्भोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानवायनमावाहयामि तत्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपतिजगा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि। विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां परशमात्यज कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्धरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वात्स्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षणम् अस्तु प्रजापति प्रजदां प्रजदां प्रजापतिः शां यन्तघोराणि शां यन्तपापानि शां यन्तगीतयः शुभानि वर्धन्तां शुभानि शां यन्तघोराणि शां यन्तपापानि शां यन्तगीतयः शुभानि वर्धन्तां शुभानि शां यन्तघोराणि शां यन्तपापानि शां यन्तगीतयः शुभानि वर्धन्तां शुभानि अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या तथापि इदं विष्णुर्विचक्रमे त्रेधा नदधेवनं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोवा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य गित्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरादनं तद्विप्रासोऽपि पुण्यमोजाग्रवागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्त्वरस्य द्रविणोदासनतस्य प्रियं सते द्रविणोदा वीरपदे मिषन्न द्रविणोधारा आसते दीर्घमायुः भद्रं कर्णे विसृणयामदेवा भद्रं पश्येमाक्षपर्यदत्राः स्तुष्टुभागं सस्तनोभिर्विषेम देवहितं यदायुः शतमिन्न शरदो अन्तिदेवा यत्रानश्चक्राजरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति बाणो मध्यारे सदा युक्तन्तोः अतिदर्जोरतिदरन्तरिक्षमतिधर्मादासपितासपुत्रः विश्वे देवा अतिथिः पञ्चजना अतिदर्जातमतिदर्जनित्वं यत्पुण्यं नक्षत्रं तत्पक्कुर्मीदोमव्यशं यदा वै सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वीत यत्कारे स्यात् पुण्याः एव कुरुते ओं भूः भूर्भुवस्वरामस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डराजकस्य श्री भूनीला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रमन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रमन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो स्वस्ति नो बृहद्धातु ओं भूः पूर्वोक्तकर्मणि पूर्वोक्तयमानाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्तो कर्मणि स्वस्तिं पुण्याहं स्वस्तिं भवन्तो भ्रमन्तो कर्मणि स्वस्तिं पुण्याहं स्वस्तिं भवन्तो भ्रमन्तो कर्मणि स्वस्तिर्ध्यास्म हव्येर्नमदो वसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधाने हमेशा वर्धयन्तः सतन्मेव सरदस्य वीराः ओं भूः पूर्वस्वरं पूर्वोक्तकर्मणि पूर्वोक्तयमानाय पुण्याहं वृद्धिं भवन्तो भ्रमन्तो कर्मऋद्ध्यतां पुण्याहं वृद्धिं भवन्तो भ्रमन्तो कर्मऋद्ध्यतां पुण्याहं वृद्धिं
भवन्तो भ्रमन्तकर्मरुद्धिरामृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्ते तथा दरामहेरणाय चक्षसे यो पश्यमतमोरसस्तस्य भार्यते हनः वशतेन मातरः तस्मा अरङ्गमावभोग्यस्य क्षया जजन्वथा आपो जनयथा जनः ॐ पवमानस्वर्जनः पवित्रेण वजर्शनिः यः पोदासपुनातमा पुनन्तु मा देवजनाः पुनन्तु मनबोधय पुनन्तु विश्व आजवः जातवेदः पवित्रपदे पवित्रेण वनाहिमा शुक्रेण देवदीत्यते अग्ने कृत्वा कर्दूकं वृणु यत्ते पवित्रमर्चिषि अग्ने वितरमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसविदः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्ते भक्मे स्तनवो वीतपृष्ठाः तजामनन्तस्य दमार्त्येषु वजग्स्यामवतयोरगीनां वैश्वानरो रश्मिभिर्मा पुनात् वादप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसामयोभिः अर्धावनी जिग्निये मा पुनीताम् अद्भिस्सवितस्त्रुभिः वरिशिष्टैर्देवमन्मभिः अग्नेरक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कुशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानि रुध्येति रसं सर्वकं सपूतमस्यादि स्तुतितं मातरिश्वन पापमानीर्यो अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पापमानी स्वस्तिजनीः सुदुःखाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणैः समृतकं हितं पापमानीर्तिशन्तनः इमं लोकमथामं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पापमानी स्वस्तिजनीः सुदुःखाहि घृतश्चितः ऋषिभिः संभृतो रसः ब्राह्मणैः समृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु वा प्राजापत्यं पवित्रं शतोत्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनेति सहमापुनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रमृणाभिपुनातमा जातवेदा मूर्तिगिन्त्या पुनात् तच्छंयोरावृणीमहे गातिं यज्ञाय गातिं यज्ञपतये नैमी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेयं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राप्यान्ति देवार्तिजो मार्जयन्तान् दक्षिणायान्ति मासाः पितरो मार्जयन्तां प्रणीत्यान्ति सः पशवो मार्जयन्तां मुनीत्यान्ति स्यापमोषधयो वनस्पतयो मार्जयन्तां मूर्ध्वायान्ति विघ्नसंवत्सरो यज्ञपधर्मार्जयन्तां मदोधराधैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्यदन्तोः समकृतं पश्यति वेदशोको धातुप्रसादान् महिमानमीशं सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त दिक्माः सप्त इमे लोका ये चितरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वे स्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वामोषधयो रसाश्च हीनीशभूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवेकमीनां मृतिर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागस्वधिर्वणानागं सोमः पवित्रमत्येतिरे भन्ने वरुणाय नमः विश्वक्सेनाय नमः पुनः पादर्घ्याजमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
अदित्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवामन्त्रभवः स्वस्तये स्वस्ति नो रुद्रः पात्रं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति मन्धामनूजरेम सूर्या चन्द्रमसा विवा पुनर्दशदाज्ञादाजानदा सङ्गामे महि स्वस्त्ययानन्तारक्षमरिष्टनेमिं महद्भूतं वाक्यसं देवतानाम् असुरग्नमिन्द्राजगं समत्सु बृहत्यशो नामामिमारोहेम अम्भोमुचामाङ्गिरा सङ्गयं यस्वस्त्यात्रेयं मनाधा जरार्क्ष्यम् प्रियादवानिशरणं प्रपद्ये स्वस्तिशं बाधे स्वभायन्नो अस्तु शुभागुं शुभाम्
शुद्धार्घ्यं निधार्घ्य शुद्धो ममत्ति सौम्यः इंद्र शुद्धो हिनोर्घ्यं शुद्धो रुद्रान् दाशुने शुद्धो वृत्रान् जग्नसे शुद्धो वाजं शिदाशने मयि देवा मह्यं जिदन्तमभयानि हव्याकोति सत्यामनसोमे अस्तु ये नोमानिकाङ्कतमच्चनाहं विश्वे देवासो अधिभोजनामे देवीश्वरन्मेरुनकृण विश्वे देवास यः वीरभं महास्महि प्रतिगामातनोभिर्मारधामत्विषते सोमराजन् जातवेदो भवनस्य रेतयः सिद्ध्यतपसो युत्यनिश्यते अग्निमश्वत्थातति हव्यवाहकं शमे गर्भाञ्जनगण्योमयो भूः घृतप्रतीको समिद्धो कृतस्यान्नम् घृतपृशस्त्वाजरितो वहन्ते घृतं पिबन् सुगिताजिक्षिदेवाने आयुर्ता अग्नि हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुजारकव्यं विदेव पुत्रमभिरक्षता दिवम् अदेन मन्यस्व मदेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुभा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् श्रीमतस्तुरुजो वेन आवह समुद्रया पपवा अस्य विष्टासतश्च यो नमसतश्च वः ॐ भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्वन्तभाषकं सोमो वीरङ्करमञ्जं ददात् साधन्यं विदत्यकं सभेकं वितस्रवणं योदरा तस्मै ॐ भूस्वममावाहयामि ॐ भवर्यज्ञाङ्कमावाहयामि ॐ सपरिन्दमावाहयामि ॐ भूर्भवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयित्तं देवतावर्धयित्तं नागस्य पुत्रे यजमानसुतर्हीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ॐ प्रोक्ष्य सोमापप्रोक्ष्यो सोमाप्रों यज्ञं देवतावर्धयित्तं नागस्य पृष्ठे यजमानोऽस्ते सप्तर्हीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ॐ प्रोक्ष्य पवित्रे स्तो वैष्णव्ये स्तो जिग्नये स्तो वाजभूते स्तो विष्णोर्मनसा भूते स्तो जिग्नस्य भावने स्तः परशुरश पवित्रे स्तो वैष्णव्यो देवसमितप्रथमवनात्तच्छद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिराभो देवीरग्रे भुवो अग्रे कुमोऽग्रयमं यज्ञं लिखिताग्रे यज्ञपतिं दत्त युष्मानिन्दुप्रणीतपुत्रतूर्ये यमिन्द्रमवृणीर्थं त्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि इंद्रस्य बाहुरस्य दक्षिणो यजमानस्य परिधिरिडयीडितः ब्रह्मण्णप्रणेष्यामि यजमानवाजं यच्छाप्रणय यज्ञं देवतावर्धयित्वा नागस्य पृष्ठे यजमानोऽस्ति सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ॐ प्रणय सोमापप्रणेष्यामि यजमानवाजं यच्छाप्रणय यज्ञं देवतावर्धयित्वा नागस्य पृष्ठे यजमानोऽस्ति सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओम प्रणय को भोजनक् प्रसभोजनक् संविशन्तान् देवीर्वच पात्राणि देव इत्यादि प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतावाहयामि रुद्राणावाहयामि आपावोपास्पृश्य श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतमावाहयामि औपासनयज्ञमावाहयामि यज्ञं विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्य भागे प्रजापतिगे कृष्णनोभामि ब्रह्मणे कृष्णनोभामि इन्द्राय कृष्णनोभामि अग्नये कृष्णनोभामि सोमाय कृष्णनोभामि अग्नये कृष्णनोभामि सोमाय कृष्णनोभामि अग्निशोमाभ्यां कृष्णनोभामि प्रजापतिगे कृष्णनोभामि ब्रह्मणे कृष्णनोभामि इन्द्राय कृष्णनोभामि वसुभ्यो कृष्णनोभामि मरुद्भ्यो कृष्णनोभामि रुद्रेभ्यो दृष्टं निर्वभामि अपावोपास्पृश्य श्रीमहाविष्णवे दृष्टं निर्वभामि बृहस्पतये दृष्टं निर्वभामि मित्राय दृष्टं निर्वभामि वरुणाय दृष्टं निर्वभामि आदित्येभ्यो दृष्टं निर्वभामि अस्भ्यः दृष्टं निर्वभामि पूष्णे दृष्टं निर्वभामि कक्षाय दृष्टं निर्वभामि कक्षदेव सोमाय दृष्टं निर्वभामि औपासनयज्ञाय दृष्टं निर्वभामि यज्ञदेव विश्वेभ्यो देवेभ्यो दृष्टं निर्वभामि सर्वदेवेभ्यो दृष्टं निर्वभामि आद्यं तृप्यतिस्त्रयामि जलं तृप्यतिस्त्रयामि अग्नेत्योदर्शि समिदसि स्वाहा अमृतमजमारुणमसि अन्तरितकमृक्षोऽन्तरिता अनातयः प्रत्युष्टकमृक्षप्रत्युष्टा अनातयः जत्तदिस्तापनात् तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्तापनात् तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्वादिपदापनात् तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्या अक्षता आच्या चरुभिः इमामे अग्निष्टगाधेनव सन्त्वेगा च शतं च सहस्रं च आयुधं विगतं च प्रगतं च अर्पणं च न्यर्पणं च समुद्रस्य मध्यं च अन्तस्य परार्धस्य इमामे अग्निष्टगाधेनव सन्तु इन्द्राय नमः अग्नये नमः यमाय नमः नृतये नमः वरुणाय नमः वाजवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदते नमः जराप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवा षष्टिचतुर्हस्रान्निगितमक्षयमर्पुतमालया अयन्तयत्म आत्मा जातवेदस्ते नेत्यस्य वर्तस्वदेत्तवर्तगिरास्मान् प्रतिगा पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधाय स्वाहा
वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुभ्य स्वाहा रुद्रेभ्य स्वाहा आपावोपस्पृश्य श्री महाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदेवत विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ओं भू स्वाहा ओं भव स्वाहा ओं सुभ स्वाहा ओं भूर्भुवस्सुभ स्वाहा अदितेन्ममग्रस्ताः अन्मदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य सखिप्रदेव पुरुषोत्तमस्य श्री भूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाग्निक्रमणे उपासनाग्नौ आघारान्ते स्वर मंत्र अक्षर क्रिया दोष प्रायश्चित्तार्थमतो देवादशत्मैष्टमहोमं होष्ये अदितेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुमा ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधेवदं समूढमस्यमागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोवादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि विसदयनो व्रतानि विस्पशे इन्द्रस्य युज्यस्य घा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे विचक्षुणादरग् स्वाहा तद्विप्रासोऽपि मन्यमो जाग्रवागं सस्समिन्धरे विष्णोर्यत्र मम पदग् स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सुभ स्वाहा ओं भूर्भुवस्सुभः स्वाहा अदितेन्ममग्रस्ताः अन्मदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसविदप्रासामीः దేవుడు దేవియునదే తెరదీరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నల కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పోగి కురులు దిద్దేరు ఒకరొకరు గగనత్తాలు చూపరే తతితో బాగాలీయరే గగనత్తాలు చూపరే తతితో
కస్తూరి ఉండనీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులీయరే तस्मै समस्त वेदार्थविदे विखनसे नमः। अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानाम् एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदव्यक्ताक्षतप्तावरणैरावृते अस्मिन् महदिब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्ताश्चदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्यसप्तलोकानाम् ऊर्ध्वभागे भूलोके भवर्लोक समर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य श्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिक्दण्डि शुण्डादण्डोत्तम्भिते अमरावते तेजोवते संयमने रक्षोवते सिन्धुवते गन्धवत्यलगावते यशोवते तिष्ठदेव पुनी विराजते इंद्राग्नियमनिर्दिमर्णवायुकुबेर ईशानाख्य अष्टलोकबालक परिपालिते लोकालोकाजलवलहिते लवणेक्षुसुरादर्पितक्षेरसुत्तोदगाख्य सप्तार्णव परिवृते जम्भोप्लक्ष कुशक्रौञ्च शाकशाल्मल पुष्पनाख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय सख्य अदृक्षद्विन्ध्यपारयात्राख्य सप्तकुलपर्वत विराजिते भारतिकं पुरुषः लीलावृतभद्राश्वेतकमालक हिरण्यकरमणककुरुवरशाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुदाम्रकभस्ति पुण्णाकगन्धर्व सौम्यवर्णभरदाख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसूयः जन्म निचायेत तत्क्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्धं दशपूर्वेषां दशापरेषां मत्वं स्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतनासेन प्रसहस्रावधाने एकैकतरापकर्षणक्रमेण सर्वरास्यपकर्षणसंहितकाले श्रीहरिलोके निवासदित्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्यामशान्तपणवाजपेयपौण्डरीकाश्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यपदमिति चतुर्विध मोक्षफलसिद्ध्यर्थम् अस्मेव देवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनीलासमेत श्री श्रीनिवास स्वामिनः श्रीविघ्नोमणीन्द्रमदानुसारविर्भक्त्वादिभिर्मण्डवादिभिर्वसिष्ठादिभिः दिव्यमहर्षिभिः ऋक्तगुह्यधर्मपुराण इतिहासकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गकौमोदये नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस भगवतशास्त्रोक्तमार्गेण आङ्गीरसभारहस्पत्य भारद्वाजत्रयाऋषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अन्तर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरसभारहस्पत्य भारद्वाजत्रयाऋषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यादिवशात् उत्पत्तिस्थितिलयकारणभूषस्य श्री महाविष्णोः परमासुदेवशर्मणः पौत्राय आङ्गीरसभारहस्पत्य भारद्वाजत्रयाऋषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्तदेवता निकुटमकुटमणिगण विजृम्भित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय
आंगीरसभारहस्पत्य भारद्वाज त्रकारुहेय प्रवरान्विता भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय दिव्यपीतांबरधराय दिव्यमाल्योभिः शोभिताय निजावताराय स्वर्णगरुड वाहनारूढाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वाभाव लावण्य तेजोर्त्राकराय अखिल शाखाध्यायिनौ श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं भार्गवस्यमन आप्नबाण और्वमैदन पञ्चारुषेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवित पादारविन्दां श्रीमहाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगोः सङ्कल्पतनयाम् उत्तरफल्गुणी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां दास्यामि ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रिकारुषेय प्रवरान्विता काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्त मनोहरीं अत्यन्त सौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः सङ्कल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीं इमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणे विजितां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजिगीर्षका कन्यां सालङ्कृतां साध्वीं सुनीलाय समेतसेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलावधिः कन्यादानमुहूर्तस्सु मुहूर्तो अस्तु
हस्ते कुरुता अथः सीता सावित्री मांगल्यं तन्तुनानेना लोकरक्षकहेतवे कंठे बध्नामि शुभाये साजीव शरदः शतम् श्रीदेव्यै नमः मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु प्रजापतिः सोमगुं राजानमसृजता तन्त्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री भूदेव्यै नमः मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదేవాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదే हेडोपजासकेष्ठाः यजिष्ठो बन्धितमस्सोषणा नो विश्वान्द्वेषागं सिप्रमध्यस्मत्स्वाहा सत्वन्नाग्ने मम भवते अस्यापशतोऽव्यष्टौ अवजक्ष्मणवर्णकं मृडानो विहमृडेककं सहवो नयेति स्वाहा त्वमग्ने अयास्या सन्मनसाहितः अयासन हव्यमोहिते ज्ञानो देहिभे षड्ग स्वाहा ॐ चित्तं च स्वाहा चित्तस्य स्वाहा आकूतं च स्वाहा आकूतस्य स्वाहा विज्ञातं च स्वाहा विज्ञानं च स्वाहा मनस्य स्वाहा चिक्वरीश्च स्वाहा दर्शश्च स्वाहा पूर्णमासच्च स्वाहा बृहच्च स्वाहा अर्धन्तरञ्च स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ गुं स्वाहा ॐ भूर्भुवस्व स्वाहा अदितेन्ममक्कस्ताः अनुमदेन्ममक्कस्ताः सरस्वतेन्ममक्कस्ताः देवसवितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यक्रमणे औपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्वा अनुमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमित प्रसुभा इमान् लाजानामित्यभिघार्या ॐ इमान् लाजानावपामि समृद्धे करणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यिन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधेनागुं रसेनोत्पज्जन्यस्य सुष्मेनोधस्ताममृताकुम् अनु विश्वाभूतत्वया वयं धाराभूतन्या इव अतिगाहे महिद्विषः इमान् लाजानावपामि समृद्धीकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यिन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधेनागुं रसेनोत्पज्जन्यस्य सुष्मेनोधस्ताममृताकुम् अनु विश्वावदत्मया वयं धारापुतन्या इमा अतिगाहे महेद्विषः ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भवस्वस्वाहा अदितेन्ममग्रस्ताः अनुमदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यक्रमणे उपासनाग्नौ सर्वप्रायश्चित्तार्थम् अतो देवादशत्वैष्णवहोमं होष्ये अदितेन मन्यस्वा अनुमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमित प्रसुभा ॐ अतो देवा अवन्तनो
विष्णुर्विचक्रमे पृथिव्या सप्तधामभे स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधे पदं समूढमस्यमागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि विश्वजगतो व्रतानि पुष्पशे इन्द्रस्य यज्ञस्य घा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः निमि विचक्षुणातरग् स्वाहा तद्विप्रासो विपण्यमो जाग्रभागं सस्यमिन्धरे विष्णोर्यत्रमं पदग् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुव स्वाहा ॐ भूर्भुवः स्वः स्वाहा अदितेन्वमग्रस्ताः नमदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासावीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीगणपते पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाग्निकर्मणि उपासनाग्नौ कर्मसात्पुण्यार्थम् उपरिष्टादन्तो होमं होष्ये अदितेन मन्यस्वा अनमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुभा यदस्य कर्मणोत्तिनेन संयत्वान्योनमिहाकरम् अग्निश्चस्विष्टकृत्वान् सर्वकृष्टिष्टकं करोतु स्वाहा अग्नये स्विष्टकृते जुहुतहुताहुतीनां कामानाकं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रे स्वादिष्टकं सर्वत्रे वानादिष्टं देवतमश्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा जन्म आत्मनो मिन्दाभूतग्निस्तत्तरः जातवेदाविदर्शनि स्वाहा पुनरग्निश्चक्षुरदात्रेन्द्रो बृहत्तनिः पुनर्मे स्विनायमं चक्षुरादत्तमुक्षो स्वाहा इष्टे स्वाहा वचनिष्टेभ्य स्वाहा भेषन्दृष्ट्यै स्वाहा अंस्कृत्यै स्वाहा दौराध्यै स्वाहा दैमीभ्य स्वाहा तनूभ्य स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधे श्रीमहि स्वाहा समितसितेजो मयधेः स्वाहा यमस्य धीमहि मृत्योर्मेवाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मेवाहि स्वाहा सोमस्य धीमहि चित्तमेवाहि स्वाहा वायोर्धीमहि प्राणान्मेवाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मेवाहि स्वाहा सप्तमे अग्ने समितः सप्तरिक्मा सप्तर्षय सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयो नीराप्रस्वा कृतेन स्वाहा प्रतधान विद्वान् अनुष्टुभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भक्तं वेदभक्तं ज्योर्भक्तं मे भक्तं वोषाधे वनस्पतिगन्धर्वाप्सरसश्चैव भक्तं अग्निर्जैनं वेदर्जैनं ज्योर्जैनं पृथ्वी जीर्णं वोषाधे वनस्पतिगन्धर्वाप्सरसश्चैव जीर्णं समन्दाम्बरिहरः विधा कृतेन समादित्यैरसभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्कां दिव्यं नभो गच्छतु यत्स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो द्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्तां वोषाधमनस्पतिगन्धर्वाप्सरसश्चैव तृप्यन्तां मे दक्षिण पितरपितामहः प्रपितामहश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्ममकृस्ताः अन्मदेन्ममकृस्ताः सरस्वतेन्ममकृस्ताः देवसविदप्रासामीः आवाहन देवताभ्यो नमः यदा सुखं यदा स्थानं प्रवेशयामि पवित्रं च पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सदसि सन्मे भूयात् स्वाहा सर्वमसि सर्वं मे भूयात् स्वाहा अक्षितमक्षत्यै जुहोमि अक्षितमसि मामे क्षेष्ठाः वरजिताकः संवचो अपावधेग स्वाहा ऊर्ध्वं यज्ञं नगितं माजीक वर्धमत्र मेधा पुष्पं पृथिव्या दिवो वा विष्णुपतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतः विष्णोः सुदनमसि दक्षिणतः विष्णोः सुदनमसि उत्तरतो विष्णोः सुदनमसि प्रात्यां विष्णोः सुदनमसि सर्वानन्यानि परसमोक्ष्या ग्रन्थीन् विस्तृत्या अर्भिप्रोक्ष्या आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पृषदयस्तदिवं गच्छतु नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमारुतयो भूतिः आदित्य सोमो नमः त्रयायुषं यमदग्ने कस्यमस्य त्रयायुषां यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषाम् त्रयायुषं यमदग्ने कस्यमस्य त्रयायुषां यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषाम् दीर्घायुत्वाय बलाय सिताय सितं च वर्चसे त्रयायुषाम् आपोहिष्टामयो भवस्तानपूर्जे तथातरामहेरणाकि रक्षसे यो शिवतमोरशस्तस्य भार्गते हनः विशतिर्ममातरः तस्मा आरङ्गमामो यस्य क्षयाय जन्मः आपो जनयथा जनः
आपो जन यथा जनः यत्तेऽग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्तेऽग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्तेऽग्ने हरस्तेनाहं हरस्वी भूयासं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधात मयि मेधा मयि प्रजा मयि इन्द्रियं दधात मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधात मन्त्रहीनं क्रियाहीनं भक्तहीनं हुदासराज कृन्तमया देव परिपूर्णतरस्तुने प्रागश्चित्तान्यशेषानि होमकर्मात्मकानि वै तानि शेषावशेषाणां कृष्णानुस्मरणं ब्रह्मकायेन वाजामनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः प्रपाद्यर्घ्यात्मनीयं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा सुखं यदा स्थानं प्रवेशयामि अग्निपुरुषाय नमः पुनः पाद्यर्घ्यात्मनीयं समर्पयामि अग्निपुरुषाय नमः गुडोपहारं निवेदयामि आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च పిడికిట తలంబ్రాల పెండ్లి కూతురు
పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు జవరాలే పెండ్లి కూతురు పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు పేరు కల జవరాలే పెండ్లి కూతురు పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి